भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रिः संकटात्मका हर दिशा देहि नमः जीवनस्य च।
हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति
इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रिः सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च
हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ इति शिवरात्रि संकटात्मका हर दिशा देहि नमः जीवनस्य च। हे भोलेनाथ
इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि संकटात्मकम् हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ
इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च हे भोलेनाथ इति शिवरात्रि सङ्कटात्मका हर दिशा देहि नमः जीवनस्य च।